हरिः ओम्। अथ श्रीमद्भागवते महापुराणे अष्टमस्कन्धे दशमोऽध्यायः। श्रीशुक उवाच इति दानवदैतेया नाविदन्नमृतं नृप युक्ताः कर्मणि यत्ताश्च वासुदेव पराङ्मुखाः साधयित्वामृतं राजन् पाययित्वा स्वकान्सुरान् पश्यतां सर्वभूतानां ययौ गरुडवाहनः सपत्नानां परां वृद्धिं दृष्ट्वा ते दितिनन्दनाः अमृष्यमाणा उत्पेतुर्देवान् प्रद्युत्यतायुधाः ततः सुरगणाः सर्वे सुधया पीतयैधिताः प्रतिसंयुयुधुशस्त्रैर्नारायणपदाश्रयाः तत्र दैवासुरो नाम रणः परमदारुणः रोधस्युदन्वतो राजन्स्तुमुलो रोमहर्षणः तत्रान्योन्यं सपत्नास्ते संरब्धमनसोरणे समासाद्य शिबिर्बाणैर्निजघ्नुर्विविधायुधैः शङ्खतुर्यमृदङ्गानां भेरीडमरिणां महान् हस्त्यश्वरथपत्तीनां नदतां निस्वनोऽभवत् रथिनो रथिभिस्तत्र पत्तिभिः सह पत्तयः हयाहयैरिभाश्चैभैः समसज्जन्त संयुगे उष्ट्रैः केचिदिभैः केचिद् अपरे युयुधुखरैः केचिद् गौरमृगैर्वृक्षैर्द्वीपिभिर्हरिभिर्भटाः गृध्रैः कङ्कैर्बकैरन्ये शेनभासैस्तिमिङ्गलैः शरभैर्महिषैः खड्गैर्गोवृषैर्गवयारुणैः शिवाभिराकुभिः केचित् कृकुलाः शशैर्नरैः बस्तैरेके कृष्णसारैर्हंसैरन्ये च सूकरैः अन्ये जलस्थलखगैः सत्त्वैर्विकृतविग्रहैः सेनयोरुभयोराजन् विविशुस्ते ग्रतोग्रताः चित्रध्वजपटैराजन् नाथपत्रैः सितामलैः वातोद्धतोत्तरोष्णीशैर्र्चिभिर्वर्मभूषणैः स्फुरद्भिर्विशदैः शस्त्रैः सुतरां सूर्यरश्मिभिः देवदानववीराणां ध्वजिन्यौ पाण्डुनन्दन रेजतुर्वीरमालाभिर्यादसामिव सागरौ वैरोचनो बलिसङ्ख्ये सोऽसुराणां च मूपतिः यानं वैहायसं नाम कामगं मयनिर्मितं सर्वसाङ्ग्रामिकोपेतं सर्वाश्चर्यमयं प्रभो अप्रतर्क्यमनिर्देश्यं दृश्यमानमदर्शनम् आस्थितस्तद्विमानाग्र्यं सर्वानीकाधिपैर्वृतः बालव्यजनच्छत्राग्न्यै रेजे चन्द्र इवोदये तस्यासन् सर्वतो यानैर्यूथानां पतयोऽसुराः नमुचिः शम्बरो बाणो विप्रचित्तेरयो मुखः द्विमूर्धा कालनाभोथ प्रहेतिर्हेतिरिल्बलः शकुनिर्भूतसन्तापो वज्रदंष्ट्रो विरोचनः हयग्रीवः शङ्कुशिरा कपिलो मेघदुन्दुभिः तारकश्चक्रदृक्शुम्भो निशुम्भो जम्ब उत्कलः अरिष्टोरिष्टनेमिश्च मयश्च त्रिपुराधिपः अन्ये पौलोमकालेय निवात कवचादयः
अलब्धभागाः सोमस्य केवलं क्लेशभागिनः सर्व एते रणमुखे बहुशो निर्जितामराः सिंहनादान् विमुञ्चन्तः शङ्खान् दद्मुर्महारवान् दृष्ट्वा सपत्नानुत्सिक्तान् बलभित्कुपितो वृषम् ऐरावतं दिक्करिणम् आरूढः शुशुभेश्वराट् यथा स्रवत्प्रस्रवणम् उदयाद्रेर्महर्पतिः तस्यासन् सर्वतो देवा नानावाहध्वजायुताः लोकपालाः सह गणैर्वायुवग्निवरुणादयः तेऽन्योन्यमभिसंसृत्य क्षिपन्तो मर्मभिर्मिथः अव्ययन्तो विशन्तोऽग्रे युधिर्द्वन्द्वयोगिनः युयोध बलिरिन्द्रेण तारकेण गुहोस्यत वरुणो हेतिना युध्यन् मित्रो राजन् प्रहेतिना यमस्तु कालनाभेन विश्वकर्मामयेन वै शम्बरो युयुधे त्वष्ट्रा सवित्रा तु विरोचनः अपराजितेन नमुचिर् अश्विनौ वृषपर्वणा सूर्यो बलिसुतैर्देवो बाणज्येष्ठैः शतेन च राहुणा च तथा सोमः पुलोम्ना युयुधे निलः निशुम्भशुम्भयोर्देवी भद्रकाली तरस्विनी वृषा कपिस्तु जम्भेन महिषेण विभावसुः इल्वलः सह वातापिर्ब्रह्मपुत्रैररिन्दम कामदेवेन दुर्मर्ष उत्कलो मातृभिः सह बृहस्पतिश्चोषणसा नरकेण शनैश्चरः मरुतो निवातकवचैः कालेयैर्वसवो मराः विश्वे देवास्तु पवलोमै रुद्राक्रोधवशैः सह तैव माजावसुरासुरेन्द्र द्वन्द्वेन संहत्य च युध्यमानाः अन्योन्यमासाद्य निजग्नुरोजसा जिगीषवस्तीक्ष्णशरासितोमरैः भुशुण्डिभिश्चक्रगदर्शिपट्टिशैः शक्त्युल्मुखैः प्रासपरश्वधैरपि निस्त्रिंशभल्लैः परिगैः समुद्गरैः समिन्दपालैश्च शिरंसि चिच्छिदुः गजास्तु रङ्गाः सुरथाः पदातयः सारोहवाः विविधा विखण्डिताः निकृत्तबाहुरुशिरोधराङ्ग्रयश्छिन्नध्वजेष्वा सतनोत्रभूषणाः तेषां पदाघातरथाङ्गचूर्णितादायोधनाद् उल्बुण उत्थितस्तथा रेणुर्दिशखं द्विमणिं च छादयन् न्यवर्तताश्रुक् श्रुतिभिः परिप्लुतात् शिरोभिरुद्धूतकिरीटकुण्डलैः समुरम्भदृग्भिः परिदष्टदच्छदैः महाभुजैः सा भरणैः सहायुधैः सा प्रास्तृता भूः करभोरुभिर्बभौ कबन्धास्तत्र चोत्पेतुः पतितस्वशिरोक्षिभिः उद्यतायुध दौर्दण्डैराधावन्तो भटान्मृधे बलिर्महेन्द्रं दशभिस्त्रिभिरैरावतं शरैः चतुर्भिश्चतुरो वाहान् एकेनारोहमार्च्छयत् सतानापततः शक्रस्तावद्भिः शीघ्रविक्रमः चिच्छेदनिशितैर्बल्लैरसम्प्राप्तान् हसन्निव तस्य कर्मोत्तमं वीक्ष्य दुर्मशः शक्तिमाददे तां ज्वलन्तीं महुल्काभां हस्तस्थाम् अयत् तां ज्वलन्तीं महुल्काभां
हस्तस्थामच्छिनद्धरिः ततः शूलं ततः प्राप्तं ततस्तोमरमृष्टयः यद्यच्छस्त्रं समादत्यात् सर्वं तदच्छिनद्विभुः ससर्जातासुरीं मायाम् अन्तर्धानगतोऽसुरः ततः प्रादुरभूच्छैलः सुरानीकोपरि प्रभो ततो निपेतुस्तरवो दह्यमानादवाग्निना शिलासटङ्कशिखराश्चूर्णयन्त्यो द्विषद्बलम् महोरगाः समुत्पेतुर्दन्तशूकाः सवृश्चिकाः सिंहव्याघ्रवराहाश्च मर्दयन्तो महागजान् यातु धान्यश्च शतशः शूलहस्ता विवाससः छिन्दिभिन्दिति वादिन्यस्तथा रक्षो गणः प्रभो ततो महाघना व्योम्नि गम्भीरपरुषस्वनाः अङ्गारान्मुमुचुर्वातैराहतास्तनयित्नवः सृष्टो दैत्येन सुमहान् वह्निश्वसनसारथिः संवर्तकैवात्युग्रो विबुधध्वजिनीमधाक् ततः समुद्र उद्वेलः सर्वतः प्रत्यदृश्यत प्रचण्डवातैरुद्धूत तरङ्गावर्तभीषणः एवं दैत्यैर्महामायैरलक्ष्य गतिभीषणैः सृज्यमानासु मायासु विषेदुसुरसैनिकाः न तत्प्रतिविधिं यत्र विदुरिन्द्रादयो नृप ध्यातः प्रादुरभूत्तत्र भगवान् विश्वभावनः ततः सुपर्णां सकृताङ्घ्रिपल्लवः पिशङ्गवासा नवकञ्जलोचनः अदृश्यताष्टायुधबाहुरुल्लसच्छ्रीकौस्तुभा नर्घ्य किरीटकुण्डलः तस्मिन् प्रविष्टे सुरकूटकर्मजा मायाविनेशुर्महिना महीयसा स्वप्नो यथा हि प्रतिबोध आगते हरिस्मृतिः सर्वविपद्विमोक्षणं दृष्ट्वा मृधे गरुडवाहमिभारिवाह आविद्यशूलमहिनो दत्तकालनेमिः तल्लीलया गरुडमूर्ध्नि पतद्गृहीत्वा तेनावहन् नृपसवाह मरिं त्र्यधीशः माली सुमाल्यतिबलौ युधिपेततुर्यचक्रेण कृत्त शिरसावतमाल्यवांस्तम् आहत्य तिग्मगदया अहनद् अण्डजेन्द्रन् तावच्छिरोच्छिनधरैर्नदतोरिणाद्यः हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे देवासुरसङ्ग्रामे दशमोऽध्यायः। श्रीकृष्णार्पणमस्तु।